अथ 55 सर्गः। श्रुत्वा हनुमतो वाक्यम् प्रश्रितम् धर्मसंहितम् स्वामि सत्कारसंयुक्तमङ्गदो वाक्यमब्रवीत्। स्थैर्यमात्ममनः शौचमानृशंस्यमथार्जवम् विक्रमश्चैव धैर्यम् च सुग्रीवेनोपपद्यते। भ्रातुर्ज्येष्ठस्य यो भार्याम् जीवतो महिषीम् प्रियाम् धर्मेण मातरम् यस्तु स्वीकरोति जुगुप्सितः। कथम् स धर्मम् जानीते येन भ्रात्रा दुरात्मना युद्धायाभिनियुक्तेन बिलस्य पिहितम् मुखम्। सत्यात् पाणिगृहीतश्च कृतकर्मा महायशाः विस्मृतो राघवो येन सकस्य सुकृतम् स्मरेत्। लक्ष्मणस्य भयेनेह नाधर्मभयभीरुणा आदिष्टामार्गितुम् सीता धर्मस्तस्मिन् कथम् भवेत्। तस्मिन् पापे कृतघ्ने तु स्मृतिभिन्ने चलात्मनि आर्यः को विश्वसेज्जातु तत्कुलीनो विशेषतः। राज्ये पुत्रः प्रतिष्ठाप्यः सगुणो निर्गुणोऽपि वा कथम् शत्रुकुलीनम् माम् सुग्रीवो जीवयिष्यति। भिन्नमन्त्रोपराद्धश्च भिन्नशक्तिः कथम् ह्यहम् किष्किन्धाम् प्राप्य जीवेयमनाथ इव दुर्बलः। उपांशुदण्डेन हि माम् बन्धनेनोपपादयेत्। शठः क्रूरो नृशंसश्च सुग्रीवो राज्यकारणात् बन्धनाच्चावसादान्मे श्रेयः प्रायोपवेशनम्। अनुजानन्तु माम् सर्वे गृहम् गच्छन्तु वानराः अहम् वः प्रतिजानामि न गमिष्याम्यहम् पुरीम्। इहैव प्रायमाशिष्ये श्रेयो मरणमेव मे। अभिवादनपूर्वम् तु राजा कुशलमेव च अभिवादनपूर्वम् तु राघवौ बलशालिनौ। वाच्यस्तातो यवीयान्मे सुग्रीवो वानरेश्वरः। आरोग्यपूर्वम् कुशलम् वाच्या मातारुमा च मे। मातरम् चैव मेतारामाश्वासयितुमर्हथ। प्रकृत्या प्रियपुत्रा सा सानुक्रोशा तपस्विनी। विनष्टमिह माम् श्रुत्वा व्यक्तम् हास्यति जीवितम्। एतावदुक्त्वा वचनम् वृद्धाम् स्थानभिवाद्य च विवेश चाङ्गदो भूमौ रुदम् दर्भेषु दुर्मनाः। तस्य संविशतस्तत्र रुदन्तो वानरर्षभाः नयनेभ्यः प्रमुमुचुरुष्णम् वैवारि दुःखिताः। सुग्रीवम् चैव निन्दन्तः प्रशंसन्तश्च वालिनम्। परिवार्याङ्गदम् सर्वे व्यवसन् प्रायमासितुम्। तद्वाक्यम् वालिपुत्रस्य विज्ञाय प्लवगर्षभाः उपस्पृश्योदकम् सर्वे प्राङ्मुखाः समुपाविशन्। दक्षिणाग्रेषु दर्भेषु उदक्तीरम् समाश्रिताः मुमूर्षवो हरिश्रेष्ठा एतत् क्षममिति स्मः। रामस्य वनवासम् च क्षयम् दशरथस्य च जनस्थानवधम् चैव वधम् चैव जटायुषः। हरणम् चैव वैदेह्या वालिनश्च वधम् तथा। रामकोपम् च वदताम् हरीणाम् भयमागतम्। ससंविशद्भिर्बहुभिर्महीधरो महाद्रिकोटप्रतिमैः प्लवङ्गमैः बभूव सन्नादितनिर्धराम् तरो भृशम् नदद्भिर्जलदैरिवाम्बरम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 55 सर्गः।